ॐ श्री वाराही श्रीवाराहीदेव्यै नमः श्री वाराही श्रीवाराहीदेवी द्वादशनामालु ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ यसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ यसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथायै नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केताय नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ यसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ समयसङ्केतायै नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ यसङ्केताय नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः ॐ पञ्चम्यै नमः ॐ दण्डनाथाय नमः ॐ सङ्केताय नमः ॐ समयेश्वर्यै नमः ॐ यसङ्केताय नमः ॐ वाराह्यै नमः ॐ पोत्रिन्यै नमः ॐ शिवायै नमः ॐ वार्ताल्यै नमः ॐ महासेनायै नमः ॐ आज्ञाचक्रेश्वर्यै नमः ॐ अरिज्ञै नमः